நமஸ்காரம். ஸ்ரீ ஆளவந்தாருடைய ஸ்தோத்திர ரத்னம், chanting with meaning on the slides. A full Upanyasam series on this stotram is available elsewhere on this channel. Shriman Venkatanathāryah Kavitarkika Kesari Vedantacharya Varyo Me Sannidhattam Sada Hridi Svadayanniha Sarvesham Trayantatham Sudurgraham Stotrayamasa Yogindra Tam Vande Yamunahvayam Yat Padam Bhoruhadhyanayam Vidvasta Sheshakalmashahayam Vastutamupayaatoham Yamuneyam namamitam Namo Namo Yamunaya Yamunaya Namo Namah Namo Namo Yamunaya Yamunaya Namo Namah Namo Chintyadbhuta-klishtam Jnana-vairagya-rashayayayam Nathaya-munayaya-gadha Bhagavad-bhakti-sindhavayayayam Namo Chintyadbhuta-klishtam Jnana-vairagya-rashayayayam Nathaya-munayaya-gadha Bhagavad-bhakti-sindhavayayayam Tasmai namo madhujidangri-saroja-tattvam Jnana-nuragamahimatishayanta-simnayayayam Nathaya Nathamunayetra paratra chapi Nityam yadiya charanau sharanam madiyam Bhuyo namo parimita-achyuta bhakti-tattvam Jnanamrita-bhivarivaha-shubhair-vachobhih Loke-vatirna paramaartha-samagra-bhakti Yogaya-nathamunaye yaminam-varahayayayayayam Tatvena yaschidachidishvara tatsvabhavam Bhogapavarga tadupayagathirudarahayam Sandarshayan niramimita purana-ratnam Tasmai namo munivaraya Parasharaya Mata-pita yuvatayas-tanaya vibhutihi Sarvam yadeva niyamena madanvayanam Adyasya nah kulapater-vakulabhiramam Srimad-tadangri-yugalam pranamami mudhnam Yanmudni me shruti-shirasu sabhati yasmin Asman-manoratha-patha sakalah sameti
स्तोष्यामि नः कुलधनं कुलदैवतं तत् पादारविन्दम् अरविन्द विलोचनस्य तत्त्वेन यस्य महिमार्णवशीकराणुः शक्यो न मातुमपि सर्वपितामहाद्यैः कर्तुं तदीयमहिमस्तुतिं उद्यताय मह्यं नमोऽस्तु कवये निरपत्रपाय यद्वा श्रमावधीयथामतिवाप्यशक्तः स्तौम्येवमेव खलु तेऽपि सदा स्तुवन्तः वेदाश्चतुर्मुखमुखाश्च महार्णवान्तः कोमज्जतोर्अणुकुलाचलयोर्विशेषः किं चैष शक्त्यतिशयेन न तेऽनुकम्प्यः स्तोतापि तु स्तुतिकृतेन परिश्रमेण तत्र श्रमस्तु सुलभो मम मन्दबुद्धये इत्युद्यमोऽयमुचितो मम चाब्जनेत्र नावेक्षसे यदि ततो भुवनान्यमूनिये नालं प्रभो भवितुमेव कुतः प्रवृत्तिः एवं निसर्गसुहृदि त्वयि सर्वजन्तोः स्वामिन्न चित्रम् इदम् आश्रितवत्सलत्वम् स्वाभाविकानवधिकातिशयेषितृत्वम् नारायण त्वयि न मृष्यति वैदिकः कः ब्रह्मा शिव शतमकः परमः स्वराडियम् त्येतेऽपि यस्य महिमार्णव विपृशहस्ते कः श्रीयः परमसत्त्वसमाश्रयः कः पुण्डरीकनयनः पुरुषोत्तमः कस्यायुतायुतशतैककलांशकांशय विश्वं विचित्रचितचित् प्रविभागवृत्तम् वेदापहार गुरुपातकदैत्यपीडा द्यापद्विमोचनमहिष्ठ फलप्रदानैः कोऽन्यप्रजापशुपति परिपातिकस्य पादोदकेन स शिवः स्वशिरोधृतेन कस्योदरे हरविरिञ्चि मुखः प्रपञ्चः को रक्षतीमम् अजनिष्ट च कस्य नाभयम् क्रान्त्वा निगीर्य पुनरुद्गिरति त्वदन्यः
केन वैष परवान् इति शक्य शङ्कः त्वां शीलरूपचरितैः परमप्रकृष्टयं सत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्रख्यातदैव परमार्थविदामतैश्च नैवासुरप्रकृतयः प्रभवन्ति बोधुम् उल्लङ्घितत्रिविधसीमसमातिशाये सम्भावनं तव परिव्रढिमस्वभावम् मायाबलेन भवतापि निगूह्यमानं पश्यन्ति केचिदनिशं त्वदनन्यभावम् यदण्डमण्डान्तरगोचरं च यद् दशोत्तराण्यावरणानि यानि च गुणाः प्रधानं पुरुषः परं पदं परात् परं ब्रह्म च ते विभूतयः वशीवदान्यो गुणवान् ऋजुः शुचिः मृदुर्दयाळुर्मधुरः स्थिरः समः कृते कृतज्ञस्त्वमसि स्वभावतः समस्तकल्याण गुणामृतोदधिः उपर्युपर्यब्जभुवोऽपि पुरुषान् प्रकल्प्यते ये शतं येत्यनुक्रमात् गिरस्त्वदेकैकगुणावधीप्सया सदा स्थिता नोद्यमतोऽतिशेरते त्वदाश्रितानां जगदुद्भवस्थितिये प्रणाशसंसार विमोचनादयः भवन्ति लीलाविधयश्च वैदिकाः त्वदीयगम्भीर मनोनुसारिणः नमो नमो वाङ्मनसातिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमो अनन्तमहाविभूतये नमो नमो अनन्तदयैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदीये न भक्तिमान् त्वच्चरणारविन्दे अकिञ्चनो अनन्यगतिः शरण्यय त्वत्पादमूलं शरणं प्रपद्ये न निन्दितं कर्म तदस्ति लोके सहस्रशो यन्न मया व्यधायि सोऽहं विपाकावसरे मुकुन्द
क्रन्दामि सम्प्रत्यगति तवाग्रे निमज्जतोऽनन्तभवार्णवान्तः चिराय मे कुलमिवासि लब्धः त्वयापि लब्धं भगवन्निदानीय अनुत्तमं पात्रमिदं दयायाम् अभूतपूर्वं मम भावि किं वा सर्वं सह्येय मे सहजं हि दुःखम् किन्तु त्वदग्रे शरणागतानां पराभवो नाथ न तेऽनुरूपः निरासकस्यापि न तावदुत्सह्यये महेशः तु तव पादपङ्कजम् रुषा निरस्तोऽपि शिशुः स्तनन्धयो न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिने पादपङ्कजये निवेशितात्मा कथम् अन्यदिच्छति स्थितैरविन्दे मकरन्दनिर्भरये मधुव्रतो नेक्षुरकं हि वीक्षते त्वदङ्घ्रिम् उद्दिश्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तदैव मुष्णाति अशुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्न संसार दवाशुषु क्षणेन निर्वाप्य परां च निर्वृतिः प्रयच्छति त्वच्चरणारुणाम्बुजय त्वयानुरागामृत सिन्धुशीकरः विलासविक्रान्त परवरालयो नमस्यदार्ति क्षपणे कृतक्षणो धनं मदीयं तव पादपङ्कजो कदा नु साक्षात् करवाणि चक्षुषा कदा पुनः शङ्करथाङ्गकल्पकय ध्वजारविन्दाङ्कुशवज्रलाञ्छनौ त्रिविक्रम त्वचरणाम्बुजद्वयो मदीयमूर्धानम् अलङ्करिष्यति विराजमानोज्ज्वलपीतवाससो स्मितातसीसून समामलच्छविः निमग्ननाभिं तनुमध्यमुन्नतो विशालवक्षस्थलशोभिलक्षणो चकासतं ज्याकिणकर्कशैः शुभैः चतुर्भिराजानो विलम्बिभिर्भुजैः
प्रियावतं सोत्पलकर्णभूषणय श्लधालकाबन्ध विमर्दशंसिभिः उदग्रपीनां सविलम्बिकुण्डलय अलकावलीबन्धुरकम्बुकन्धरं मुखश्रियान्यकृतपूर्णनिर्मला मृतांशुबिम्बाम्बुरुहोज्ज्वल श्रियं प्रबुद्धमुग्धाम्बुजचारुलोचनं सविभ्रमभ्रूलतम् उज्ज्वलाधरं शुचिस्मितं कोमलकण्ठं उन्नसं ललाटपर्यन्त विलम्बितालकं स्फुरत्किरीटाङ्गदहारकण्डिका मणीन्द्रकाञ्ची गुणनूपुरादिभिः रथाङ्गशङ्खासि गदाधनुर्वरैः लसत्तुलस्याः वनमालयोज्ज्वलं चकर्तयस्या भवनं भुजान्तरं तव प्रियं धाम यदीयजन्मभूः जगत्समस्तं यदपाङ्गसंश्रयं यदर्थम् अम्भोधिरमन्त्यबन्धि च स्ववैश्वरूप्येण सदानुभूतयापि ये अपूर्ववद्विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सहासीनम् अनन्तभोगिनी प्रकृष्टविज्ञान बलैकधामनि फणामणिव्रातमयूखमण्डलय प्रकाशमानोदर दिव्यधामनि निवासशय्यासनपादुकांशुको पधानवर्षातपवारणादिभिः शरीरभेदैस्तव शेषतां गतैः यथोचितं शेष इतीरिते जनैः दाससखा वाहनम् आसनं ध्वजः यस्ते वितानं व्यजनं त्रयीमयः उपस्थितं तेन पुरोगरुत्मथा त्वदङ्घ्रिसम्मर्दक्षिणाङ्कशोभिना त्वदीयभुक्तोजितशेषभोजिना त्वया निसृष्टात्मभरेण यद्यथा प्रियेण सेनापतिना न्यवेदितत् तथानुजानन्तम् उदारवीक्षणैः अथाखिलक्लेशमलैः स्वभावतः त्वदानुकूल्यैः करसैस्तवोचितैः
गृहीत तत्तत्परिचारसाधनैः निषेव्यमाणं सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भरय प्रबुद्धया मुग्ध विदग्धलीलया क्षणाणुवत्क्षिप्तपराधिकालया प्रहर्षयन्तो महिषीं महाभुजम् अचिन्त्य दिव्याद्भुतनित्ययौवनय स्वभावलावण्यमयामृतोदधिम् श्रियं भक्तजनैकजीवितं समर्थम् आपत्सखम् अर्थिकल्पकम् भवन्तमेवानुचरन्निरन्तरम् प्रशान्तनिश्शेष मनोरथान्तरः कदाहम् ऐकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि सनाथजीवितः धिगशुचिम् अविनीतं निर्दयं मामलज्जं परमपुरुषयोऽहम् योगिवर्याग्रगण्यैः विधिशिवसनकाद्यैः ध्यातुम् अत्यन्तदूरम् तव परिजनभावम् कामये कामवृत्तः अपराधसहस्रभाजनम् पतितं भीमभवार्णवोदरय अगतिं शरणागतं हरे कृपया केवलम् आत्मसात् कुरु अविवेकघनान्धदिङ्मुखे बहुधा सन्ततदुःखवर्षिणि भगवन् भवदुर्दिने पथः स्खलितं मामवलोकयाच्युतः न मृषा परमार्थमेव मे शृणु विज्ञापनं एकमग्रतः यदि मे न दयेष्यसे ततो दयनीयस्तव नाथ दुर्लभः तदहं त्वदृतेन नाथवान् मदृते त्वं दयनीयवान् च विधिनिर्मितं येतमन्वयम् भगवन् पालय मास्मजीहवः वपुरादिषु योऽपि कोऽपि वा गुणदोषानि यथा तथा विधः तदयं तव पादपद्मयोः अहम् अद्यैव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहम् सकलं तद्धि तवैव माधव नियतस्वं इति प्रबुद्धधीः अथवा किं नु समर्पयामि ते अवबोधितवानिमं यथा मयि नित्यां भवदीयतां स्वयं कृपयैवम् अनन्यभोग्यतां भगवन् भक्तिम् अपि प्रयच्छ मे
तव दास्य सुखैकसङ्गिनां भवनेष्वस्वपि कीटजन्ममेयम् इतरावसथेषु मास्मभूत् अपि मे जन्म चतुर्मुखात्मना सकृत्वदाकारविलोकनाशयां तृणीकृतानुत्तमभुक्तिमुक्तिभिः ये महात्मभिर्माम् अवलोक्यतां नय क्षणेऽपि ते यद्विरहोति दुस्सहम् न देहं न प्राणा न च सुखम् अशेषाभिलषितं न चात्मानं नान्यत् किमपि तव शेषत्वविभवात् बहिर्भूतं नाथ क्षणमपि सहे यातु शतधा विनाशं तत्सत्यं मधुमथन विज्ञापनम् इदं दुरन्तस्यानादेरपरिहरणीयस्य महतो निहीनाचारोऽहं नृपशुः अशुभस्यास्पदमपि दयासिन्धो बन्धो निरवधिकवात्सल्यजलधेय तव स्मारं गुणगणं इति चामि गतभिः अनिच्छन्नप्येवं यदि पुनरिदिच्छन्निवरजय स्तमश्चन्न षद्मस्तुतिवचनभङ्गीमरचयं तथापीथं रूपं वचनम् अवलम्ब्यापि कृपया त्वमेवैवं भूतं धरणिधर मे शिक्षय मनः पिता त्वं माता त्वं दयिततनयस्त्वं प्रियसुहृद् त्वमेव त्वं मित्रं गुरुरसि गतिश्चासि जगतां त्वदीयस्त्वद्वृत्यस्तव परिजनस्त्वद्गतिरहं प्रपन्नश्चैवं सत्यहमपि तवैवास्मि भरः जनित्वाहं वंशे महति जगति ख्यातयशसां शुचीनां युक्तानां गुणपुरुषतत्त्व स्थितिविदां निसर्गादेव त्वच्चरण कमलैकान्तमनसाम् अधोधः पापात्मा शरणद निमज्जामि तमसि ये अमर्यादः शूद्रः चलमतिरसूया प्रसवभूः कृतघ्नो दुर्मानि स्मर परवशो वञ्चनपरः नृशंसः पापिष्टः कथमहम् इतो दुःखजलधेय अपारादुत्तीर्णस्तव परिचरेयं चरणयोः रघुवर यदभूस्त्वं तादृशो वायसस्य
प्रणत इति दयालुः यच्च चैद्यस्य कृष्णः प्रतिभवम् अपराधुः मुग्ध साहायुज्यतो भूः वद किम् अपदमागस्तस्य तेऽस्ति क्षमाय ननु प्रपन्नः सकृदेव नाथय तवाहमस्मीति च याचमानः तवानुकम्प्यः स्मरतः प्रतिज्ञाम् मदेकवर्जं किमिदं व्रतं ते ननु प्रपन्नः सकृदेव नाथय तवाहमस्मीति च याचमानः तवानुकम्प्यः स्मरतः प्रतिज्ञाम् मदेकवर्जं किमिदं व्रतं ते अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिम् आत्मवन्तं पितामहं नाथ मुनिं विलोक्य प्रसीद मद्वृत्तम् अचिन्तयेत्वा अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिम् आत्मवन्तं पितामहं नाथ मुनिं विलोक्य प्रसीद मद्वृत्तम् अचिन्तयेत्वा इति श्रीस्तोत्ररत्नम् समाप्तम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।